नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। इदानीम् एवम् उक्तं कि इति चैवं सहस्रशो विद्या विद्या विषयभेदेन ब्रह्मणो द्विरूपतां दर्शयन्ति वाक्यानि, नाम वेदान्तवाक्यानि। विद्याविषयः ज्ञेयं निर्गुणत्वं सत्यम्, अविद्याविषयः यद् उपास्यं सगुणत्वं तत्। अतः एकस्य एव ब्रह्मणः रूपद्वयं श्रुतयः दर्शयन्ति। इदानीमुच्यते तत्र अविद्यावस्थायां ब्रह्मणः उपास्योपासकादि लक्षणः सर्वो व्यवहारः। इदानीं ब्रह्म उपास्यमस्ति, एषः उपासकः अस्ति, मध्ये उपासनम् अस्ति। तर्हि एवम् उपास्य उपासकादि लक्षणः एषः सर्वोऽपि व्यवहारः सः अविद्यावस्थायाम् एव भवति, नाम द्वैतावस्थायामेव सम्भवति। अद्वैतावस्थायां तु उपास्य उपासक व्यवहारः अपि न सम्भवति। अतएव पूर्वमुक्तं तत्र को मोह एतत् यत्र त्वस्य सर्वम् आत्मैवाभूत् तत्केन कं पश्येत्। अतः इत्युक्ते किम् आगतं कि उपनिषत्सु निर्गुण ब्रह्म विषयक वाक्यानि अपि सन्ति, सगुण ब्रह्म विषयक वाक्यानि अपि सन्ति। यत्र सगुण ब्रह्म विषयक वाक्यानि सन्ति तत्र ब्रह्म उपास्यमस्ति, ब्रह्म उपास्यमस्ति इत्युक्ते तत्र उपासना विहिता वर्तते न। उपासनम् उपासना उपास्तिः अर्थ एतेषां त्रयाणामपि अर्थः एक एव अस्ति। उपास्ति इत्यपि अस्ति कुत्रचित्, उपास्ति उपासना उपासनम्। अतः तर्हि इदानीम् एवं प्रश्नः भवितुमर्हति कि यदि उपनिषद्भिः निर्गुणं ब्रह्म एव तात्पर्येण प्रतिपाद्यम् अस्ति, तर्हि उपनिषद् सगुणब्रह्मणः प्रतिपादनमेव किमर्थं कुर्वन्ति इत्युक्ते याथार्थ्येन अन्ततः निर्गुणं ब्रह्म एव, निर्गुणं निष्क्रियं निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनं यद् ब्रह्म वर्तते तदेव ब्रह्म सर्वेषामपि उपनिषद्वाक्यानां तात्पर्येण प्रतिपाद्यम् अस्ति। तर्हि उपनिषदः सगुणब्रह्मणः प्रतिपादनं किमर्थं कुर्वन्ति? तदा उच्यते सगुणब्रह्मणः प्रतिपादनम् उपासनार्थं कुर्वन्ति। उपासनार्थं कथं? तर्हि एकः न्यायः वर्तते, सः उच्यते गुडजिह्विका न्यायः। गुडजिह्विका न्याय इत्युक्ते न श्रुतं न। कश्चित् लघुबाल इदानीं चिन्तयतु चिन्तयतु भवती इदानीं ज्वरग्रस्ता अस्ति, रुग्णा अस्ति न। तर्हि भवत्याः कृते तु ज्ञानम् अस्ति यत् अस्तु अहम् इदानीं रुग्णा अस्मि, वैद्यस्य सकाशे गच्छति, वैद्यः गुलिकां ददाति, अनन्तरं गुलिका भक्षणे कटु भवति। तथापि भवती जानाति एतत् कटुः अस्ति, किन्तु तथापि यतः एतत् कटुः अस्ति, किन्तु यदि न अहं यदि खादिष्यामि तर्हि मम ज्वरः अपगतः न भवति। तथापि अस्माभिः तत् खाद्यते, रुचिकरं न भवति। औषधं यद् भवति तद् रुचिकरं न भवति, तथापि अस्माभिः खाद्यते। किमर्थं? यदि न खाद्यते तर्हि रोगः न गच्छति, रोगः न अपगच्छति, अतः खाद्यते। किन्तु यः लघुबालः वर्तते सः चिन्तयतु ज्वरग्रस्तः वर्तते, 2 वर्षीय 3 वर्षीय लघुबालः ज्वरग्रस्तः वर्तते। इदानीं तस्य कृते एवम् उपदेशं करोतु कि भो बाल, त्वं रुग्णः असि, एतत् औषधम् अस्ति, गुलिका अस्ति, खादतु। किन्तु तस्य बालकस्य तेन बालकेन किञ्चित् एवं यदि भुज्यते, अत्यन्तं कटुः अस्ति, सः पुनः फुत्कारं कृत्वा बहिः क्षिपति, इत्युक्ते न खादति। इदानीं तस्मै भ्रशम् उपदेशः क्रियते। ओहो, यदि गुलिकां न खादति तर्हि तव ज्वररोगः न अपगच्छति, तथापि सः न खादति। तर्हि माता किं करोति? गुडं तद् यद् गुलिका अस्ति कटु, तद् गुडेन लेपयति, उपरि आवरणं किञ्चित् मधुरस्य गुडस्य आवरणं किञ्चित् करोति।
अनन्तरं ददाति बालकः एतत् मधुरमस्ति खादति न एतत् गुडजिह्विकान्यायः इति उच्यते। इत्युक्ते निर्गुणं ब्रह्म यद् वर्तते तद् निर्गुणं ब्रह्म अत्यन्तं ये नाम यथा निरुक्तकाराः वदन्ति साक्षात्कृतधर्माणः ऋषयो बभूवुः। अतः एतादृशः ये ऋषयः वर्तन्ते तेषां कृते एव तद् निर्गुणं ब्रह्म ज्ञेयं भवति अथवा बुद्धिगोचरं भवति। सर्वेषां सामान्यजनानां कृते निर्गुणं ब्रह्म कदाचित् तेषां बुद्धिपथमपि न आरोहति। तेषां कृते किमपि ज्ञानं न भवति। ब्रह्म कीदृशम् अस्ति? निर्गुणम् अस्ति, निष्क्रियं विभु व्यापकं सच्चिदानन्दस्वरूपम्। अतः सामान्यजनः विद्वांसः कदाचित् एतत् सर्वं श्रुत्वा किञ्चित् किञ्चित् तेषां बोधः भवति, किन्तु सामान्यजनानां किञ्चिदपि बोधः भवति। ब्रह्म कीदृशम् अस्ति? सच्चिदानन्दस्वरूपं ब्रह्म। तेन किं न तेन किं कर्तव्यं, मया किं कर्तव्यम् इति सामान्यजनः वदति किल। अतः भगवती श्रुतिः किं करोति? सर्वेषां भगवती श्रुतिः तु यथा माता स्वपुत्राणां सर्वेषामपि यथा समानरूपेण हितम् इच्छति, तद्वदेव भगवती श्रुतिः भगवान् वेदः अपि सर्वेषामपि हितम् इच्छति, सर्वेषां प्राणिनां हितम् इच्छति। अतः यस्य यथा सामर्थ्यम् अस्ति तस्मै तथैव शास्त्रेण उपदेशः क्रियते, तथैव शास्त्रेण उपदेशः क्रियते। अतः कुत्रचिदेवं पद्यमस्ति, निर्गुणं परं ब्रह्म साक्षात्कर्तुम् अनीश्वराः। निर्गुणं परं ब्रह्म साक्षात्कर्तुम् अनीश्वराः। अनीश्वराः इत्युक्ते ये असमर्थाः सन्ति। यत् निर्गुणं परं ब्रह्म वर्तते तस्य परब्रह्मणः साक्षात्कारे ये जनाः असमर्थाः सन्ति, अनीश्वराः सन्ति, तर्हि श्रुत्या उपनिषदा किं क्रियते? निर्गुणं परं ब्रह्म साक्षात्कर्तुम् अनीश्वराः सगुणं सविशेषणैः तदेव ब्रह्म निरूप्यते। तदेव ब्रह्म इत्युक्ते निर्गुणं निष्क्रियं शान्तं निर्विद्यं यद् ब्रह्म वर्तते तदेव ब्रह्म तेषां मन्दानाम् अनुकम्पार्थं तेषां कृते सगुणरूपेण निरूप्यते। यदा सगुणरूपेण तस्य ब्रह्मणः निरूपणं क्रियते तर्हि सगुणब्रह्मणः उपासनं भवितुमर्हति। इदानीं ब्रह्म शान्तः अथवा ब्रह्म सत्यसङ्कल्पः, सत्यकामः, सर्वरसः, सर्वगन्धः अस्ति, तर्हि किं करणीयम्? उपासना कर्तव्या, चिन्तनं कर्तव्यं, ब्रह्मणः चिन्तनं कर्तव्यं। निर्गुणस्य ब्रह्मणः तथा ध्यानं कर्तुं न शक्यते, यतोहि ध्यानार्थं गुणः आवश्यकः वर्तन्ते। ध्यानार्थं चिन्तनार्थं गुणः आवश्यकः वर्तन्ते। निर्गुणं ब्रह्म तु तद् गुणरहितम् अस्ति। अतः सगुणब्रह्मणः निरूपणं क्रियते। अनन्तरं सगुणब्रह्मणः या उपासना वर्तते सा उपासना अपि भिन्ना भिन्ना वर्तते। उपासना यदि भिन्ना अस्ति, यद्यपि उपास्यम् एकमेव ब्रह्म वर्तते, किन्तु एकस्य एव ब्रह्मणः उपासना भिन्ना भिन्ना अस्ति। अतः भिन्नायाः उपासनायाः फलमपि भिन्नं भिन्नं भवति। एवं किल, यथा अत्र अध्यापकः एकैव पाठयति, समानरूपेण अत्र ये छात्राः भवन्ति सर्वेषां कृते समानरूपेण पाठयति, किन्तु तथापि सर्वेपि छात्राः समानरूपेण न गृह्णन्ति, भिन्नभिन्नरूपेण गृह्णन्ति। परीक्षायां पुनः लिखन्ति तदानीम् अङ्काः अपि भिद्यन्ते, समानाः न भवन्ति। तद्वदेव अतः उच्यते तत्र इत्युक्ते उपनिषत्सु यत्र यत्र सगुणब्रह्मणः उपासनानि निरूपितानि सन्ति तत्र कानिचित् उपासनानि, कानिचित् ब्रह्मणः उपासनानि अभ्युदयार्थानि, कानिचित् अभ्युदयार्थानि इत्युक्ते यद्यपि सर्वेषामपि उपासनानां मुख्यं फलं किम् अस्ति? मुख्यं फलम् अस्ति चित्तेकाग्र्यं सम्पाद्य ज्ञानस्य उत्पत्तिः। एतदेव सर्वेषाम् उपासनानां मुख्यं फलम् अस्ति। चित्तेकाग्र्यम्, अनन्तरं चित्तेकाग्र्यद्वारा ज्ञानस्य उदयः भवति। एवम् अतः कानिचित् अभ्युदयार्थानि, अभ्युदय नाम एवं फलम् इहलोके वा परलोके यद् फलम् अस्ति तत् फलं, तस्य फलस्य प्राप्तिः भवति। तदस्ति किल वैशेषिक सूत्रे धर्मस्य लक्षणं किम् अस्ति? यतः अभ्युदय निःश्रेयस सिद्धिः स धर्मः। तत्र अभ्युदय पदस्य कः अर्थः?
इहलोके परलोके च यत् फलम् अस्ति तस्य प्राप्ति। अतः यतः नाम यस्मात् अभ्युदयः अपि च निःश्रेयसः मोक्षः, इहलोके परलोके च फलप्राप्तिः भवति, अन्ते च मोक्षस्य प्राप्तिः भवति, यस्मात् भवति सः धर्मः एव। अतः कानिचित् उपासनानि अभ्युदय फलार्थानि सन्ति, कानिचित् क्रममुक्त्यर्थानि सन्ति, है न। क्रममुक्त्यर्थानि नाम उपासनं नाम दहरा यथा दहरोपासनम् अस्ति। चान्दोग्योपनिषदि प्रायः 32 उपासनानि उक्तानि सन्ति। मया अत्रैव श्रुतमासीत् वेदान्ते दहरोपासनं। दहरोपासनं, प्राणोपासनं, भूमोपासनं, आकाशोपासनं, संवर्गोपासनम् एवं उपासनं तत्र विद्या शब्देन इति निर्दिष्टमस्ति। दहर विद्या, भूम विद्या, प्राण विद्या, संवर्ग विद्या, आकाश विद्या एवं रूपेण 32 विद्याः केवलं चान्दोग्योपनिषदि उक्ताः सन्ति। चान्दोग्ये 32 विद्याः उक्ताः सन्ति, 32 उपासनानि उक्तानि वर्तन्ते। अतः कानिचित् उपासनानि क्रममुक्त्यर्थानि। क्रममुक्त्यर्थं नाम क्रममुक्तिः। वेदान्ते मुक्तिः यदस्ति किल तत् जीवन्मुक्तिः विदेहमुक्तिः इति रूपेण स्वीक्रियते, है न। अतः जीवन एव यदि कश्चन मुक्तः भवति सः जीवन्मुक्तः इति उच्यते। यथा राजा जनकः, शुकदेवः, एते सर्वेपि जीवन्मुक्ताः। शरीरम् अस्ति तथापि मुक्ताः सन्ति, जीवन्मुक्ताः। अनन्तरम् एतादृश जीवन्मुक्तानां यदा शरीरमपि नश्यति तदानीं विदेहमुक्ति। विगतः देहः यस्य सः विदेहः तस्य मुक्ति विदेहमुक्ति। यदा देहस्यापि नाशः भवति तदानीं विदेहमुक्ति। देहनाशानन्तरं नाम देहनाशे सति या मुक्तिः सा विदेहमुक्ति। अनन्तरं विद्यमाने एव देहे या मुक्तिः वर्तते, इत्युक्ते जीवन्नेव यः मुक्तः भवति स जीवन्मुक्तः भवति। जीविते सति एवमेव। इदानीम् इयं या नाम विदेहमुक्तिः वर्तते, कदाचित् किं भवति तत्र क्रममुक्तिः इत्यपि वर्तते। क्रममुक्तिः इत्युक्ते इदानीं चिन्तयतु, कश्चित् सन्यासी वर्तते, कश्चित् सन्यासी वर्तते। अनन्तरं तस्य यः सन्यासः वर्तते सः विद्वत् सन्यासः वर्तते, इत्युक्ते यथार्थसन्यासः वर्तते। अनन्तरं तस्य ज्ञानस्य उदयः अपि जातः वर्तते। तर्हि तस्य यदा शरीरस्य मरणं भवति तदानीं सः मुक्तः भवति। किन्तु चिन्तयतु, कश्चित् ग्रस्थः वर्तते, न सः विधि बोधितं यत्किमपि धर्माचरणम् अस्ति न तत् स्वजीवने पालयति। ब्रह्मचर्याश्रम, ग्रस्थाश्रम, वानप्रस्थाश्रम एवं रूपेण सर्वं सः परिपालयति। यद्यद् शास्त्रेण वेदेन उद्दिष्टमस्ति सन्ध्यावन्दनादिकं तत् सर्वम् आजीवनं करोति। किन्तु चिन्तयतु, नाम तादृशस्य ज्ञानस्य उदयः न जातः येन ज्ञानेन मोक्षस्य प्राप्तिः भवेत्, किन्तु किञ्चित् ज्ञानं तु उत्पन्नमस्ति। पूर्णं ज्ञानं न उत्पन्नं येन सर्वविध अज्ञानस्य नाशः भवेत्, अविद्यायाः नाशः भवेत्, मोक्षस्य प्राप्तिः भवेत्, तथा ज्ञानं न उत्पन्नं। तदानीम् एतादृशस्यापि पुनर्जन्म तु भवत्येव। यतोहि यावत्पर्यन्तं मोक्षः न मोक्षप्राप्तिर्नास्ति तावत्पर्यन्तं जन्म तु भवत्येव। तदानीं क्रममुक्तिः किं वदति कि एतादृशस्य यदा मरणं भवति तदानीं सः ऊर्ध्वलोकेषु जन्म प्राप्नोति, है न। भूलोकः अस्ति, तत्र भुवः, महः, जनः, तपः, सत्यलोकादिषु तत्र सः तत्र गच्छति, है न। एतस्य शरीरस्य पतनानन्तरं सः तेषु लोकेषु गच्छति। जन्म इत्युक्ते जन्म नाम किं? जन्म इत्युक्ते यथा मातुः गर्भात् जन्म अत्र भूलोके भवति तथा सर्वत्र जन्म इति न। जन्म इत्युक्ते शरीरसम्बन्धः, नवीनस्य शरीरस्य प्राप्तिः भवति। तद् शरीरम् अस्माकं यथा एतत् पञ्चभौतिकमस्ति, प्राकृतमस्ति, केषाञ्चन अप्राकृतं भवति, केषुचित् लोकेषु केषाञ्चित् जलीयं भवति, वायवीयं भवति, आकाशीयं भवति, तेजसमपि शरीरं भवति। तरक्सङ्ग्रहे पठितं किल शीतस्पर्शवत्यः आपः ताः द्विविधाः, तत्र सर्वत्र अस्ति किल। शरीरेन्द्रिय ताः पुनः त्रिविधाः, शरीरेन्द्रिय विषयभेदाः। शरीरं वरुणलोके प्रसिद्धं, तर्हि वरुणलोके यदि शरीरं भवति तद् वारुणीयं शरीरं भवति, नाम जलीयं शरीरं भवति। महोदय, ये योगिजनाः भवन्ति, बहु श्रुतमस्ति अस्माकं सम्प्रदायपरम्परायाम् आचार्याः भवन्ति, ते स्वदेहं विलीनं कुर्वन्ति, तर्हि ते कुत्र गच्छन्ति?
कुत्र गच्छन्ति? ते एवं तु श्रूयते यत् ते अत्रैव भवन्ति एवं तर्हि ते कुत्र गच्छन्ति? अर्थात् ते द्वितीयं लोकं प्राप्नुवन्ति। एतत् पाञ्चभौतिकं किमस्ति तत्सहितम् एवं भवन्ति। तर्हि ते द्वितीयं लोकं प्राप्नुवन्ति उत अत्रैव? न, तत्रापि एवमस्ति कि एतस्य यथा पाञ्चभौतिकशरीरस्य मर्यादा एतस्मिन् लोके एव भवितुमर्हति। अत एव तु नाम एतेन पाञ्चभौतिकशरीरेण स्वर्गे स्थितिः न भवितुमर्हति, नाम तत्र शाश्वती स्थितिः न भवितुमर्हति। तत्रत्यं शरीरं किञ्चित् भिन्नं भवति। अतः तत्तत् लोकगतं शरीरं भिन्नं भिन्नं भवति। अतः उच्यते किल कि अत्युत्कटं यदि पुण्यं वा पापं भवति तर्हि तस्य फलभोगः एतस्मिन् शरीरे न भवति। केनचित् चिन्तयतु अति उत्कटं पापं कृतमस्ति तर्हि तस्य फलभोगः एतस्मिन् शरीरे न सम्भवति। यतो हि एतद् यत् पांचभौतिकं शरीरमस्ति तस्य काचित् मर्यादा अस्ति कि 3rd डिग्री तक टॉर्चर देंगे तो मुश्किल से सहन कर सकता है, 3rd डिग्री को थोड़ा सा भी बढ़ाएंगे तो मर जाएगा। पुलिस वाले ऐसा करते तो मर जाता है ना। तो मरणम् इत्युक्ते मूर्छा अथवा मरणम् इत्युक्ते इदानीं दुःखस्य अनुभवः नास्ति किल। तर्हि किं क्रियते? इदानीं सः तर्हि नरकं प्रति गच्छति। तत्र कस्मिन् देहे तत्र नारकीयं किमपि शरीरं प्राप्यते। मयापि एवं श्रुतं। नारकीयं किमपि शरीरं प्राप्यते। अनन्तरं तस्य शरीरस्य किं वैशिष्ट्यमस्ति कि तस्मिन् शरीरे महती वेदना भवति, तदानीमपि तस्य मरणं न भवति, केवलं वेदना एव भवति। अतः एव नरकं नाम तत्र दुःखयोनिः अस्ति किल। एतस्मिन् शरीरे तु किं यदि काचित् अधिका यदि वेदना दीयते शरीरस्य मरणं भवति, किन्तु केनचित् अत्यन्तम् उत्कटं पापं कृतम् अस्ति तर्हि तस्य फलभोगः मनुष्यशरीरे तु पूर्णरूपेण न भवितुम् अर्हति। अतः तत्र सः फलं भुङ्क्ते, तत् शरीरं प्राप्यते। अतः क्रममुक्ति इत्युक्ते एतादृशाः ये महापुरुषाः भवन्ति ते ऊर्ध्वलोकेषु गच्छन्ति। अनन्तरं तद् ज्ञानं भवति। तद् ज्ञानम् एकं तु परोक्षं ज्ञानं भवति, एकम् अपरोक्षं ज्ञानं भवति। अतः मोक्षस्य कारणभूतं ज्ञानम् अपरोक्षं भवति। अतः अपरोक्षज्ञानेनैव मोक्षस्य प्राप्तिः भवति, न तु परोक्षज्ञानेन। अतः पञ्चदश्यां ब्रह्म अस्ति इति परोक्षं ज्ञानमस्ति, ब्रह्म अस्मि इति अपरोक्षं ज्ञानमस्ति। यदा अनुभूतिः भवति अहं ब्रह्म अस्मि तद् अपरोक्षं ज्ञानमस्ति। ब्रह्म अस्ति इत्युक्ते ब्रह्मविषयकं ज्ञानं तु अस्ति, किन्तु कीदृशम् अस्ति? परोक्षं ज्ञानमस्ति। परोक्षम् इत्युक्ते अनुभूतिजन्यं नास्ति, तद् अनुभूतिजन्यं नास्ति इति। तर्हि एवं रूपेण यदा सः लोकान्तरे तत्र यदा परोक्षज्ञानं तु प्रागेव विद्यते, यदा तत्र सः अपरोक्षं ज्ञानं प्राप्नोति तदानीं तस्य मुक्तिः भवति। अतः साक्षात् मुक्तिः तस्य न जाता, क्रमद्वारा मुक्तिः जाता। भूलोकात् सः उपरि लोकं गतवान्, ततः परं तस्य मुक्तिः जाता। एवं क्रमेण मुक्तिः, अतः क्रममुक्तिः। अतः क्रममुक्त्यर्थानि अपि कतिपय उपासनानि भवन्ति। अनन्तरं कानिचित् कर्म समृद्ध्यर्थानि, कानिचन उपासनानि यथा उद्गीत उपासनादिकं यदुच्यते। उद्गीतो नाम ओङ्कार, सद्योमुक्ति इत्युक्ते साक्षात् यदा शरीरस्य पातः साक्षात् मोक्षः। सद्योमुक्तिः क्रममुक्तिः। सद्योमुक्ति नाम विदेहमुक्ति। विदेहमुक्तिः द्विप्रकारेण इति उक्तमस्ति। कुत्र? एवमेव विदेहमुक्ति यद् वर्तते तद्विप्रकारेण। कथं? सद्योमुक्ति क्रममुक्तिः। सद्योमुक्ति क्रम। सद्योमुक्ति इत्युक्ते मरणं जातं साक्षात् ब्रह्मणि लीनः जातः इति सद्योमुक्ति। क्रममुक्ति इत्युक्ते मरणं तु जातं, यद्यपि सः मरणं तु जातं किन्तु साक्षात् तस्य मोक्षः न जातः, सः लोकान्तरे गतः। तत्र यदा अपरोक्षं ज्ञानं प्राप्नोति तदानीं तस्य मोक्षः भवति। अतः विदेहमुक्ति एवं रूपेण सद्योमुक्ति क्रममुक्ति भेदेन द्विविधा। अतः यथा उद्गीतादि उपासनं वर्तते तत् कर्म समृद्ध्यर्थानि उपासनानि भवन्ति। अतः तेषां गुणविशेषोपाधि भेदेन भेदः, तेषां नाम तेषाम् उपासनानां
है न गुणविशेषोपाधिभेदेन भेदः भवति नाम उपासनस्य गुणाः भिन्नाः भवन्ति अतः गुणविशेषोपाधिभेदेन भेदः भवति। महोदय तत्र गत्वा अपि कथं ते सत्सङ्गं प्राप्नुवन्ति? तत्र एवम् अस्ति यथा ते सत्यलोकं गच्छन्ति, सत्यलोके कश्चित् एकः अमानवः वर्तते इति छान्दोग्यः वर्तते, कश्चित् एकः एतादृशः अमानवः वर्तते है न यस्य कृते ब्रह्मणः अपरोक्षं ज्ञानम् अस्ति, यस्य कृते ब्रह्मणः अपरोक्षं ज्ञानम् अस्ति सः एनान् ब्रह्म उपदिशति। तच्छान्दोग्ये कश्चित् मन्त्रः अस्ति, सः यः अमानवः वर्तते, अमानव इत्युक्ते अस्मादृशः नास्ति, सः कश्चित् अमानवः वर्तते, तत्र अमानव इत्येव शब्दः वर्तते कि कश्चित् अमानवः वर्तते सः एनान् ब्रह्म उपदिशति। अनन्तरं तत्र मन्त्रः वर्तते स एनान् ब्रह्म गमयति, स एनान् ब्रह्म गमयति, गमयति नाम प्रापयति, अपरोक्षज्ञानं दत्वा ब्रह्म प्रापयति इति तत्र छान्दोग्ये एतत् सर्वम् आयाति। छान्दोग्ये इत्युक्ते अत्यन्तम् उपासनाविषये अत्यन्तं विशिष्टं वर्तते। अनन्तरं कर्मविषये अपि च ज्ञानविषये बृहदारण्यकं, किन्तु अत्यन्तं बृहद् वर्तते। अत उच्यते पश्यतु एक एव तु परमात्मा ईश्वरः इत्युक्ते इदानीं परमात्मा अथवा ईश्वरः एक एव न, अतः एक एव तु परमात्मा ईश्वरः तैस्तैर्गुणविशेषैः विशिष्टः उपास्यः। एक एव परमात्मा उपास्यः यद्यपि भवति तथापि यथा गुणोपासनमेव फलानि भिद्यन्ते, किन्तु तस्य एकस्यैव परमात्मनः यानि उपासनानि सन्ति तानि उपासनानि भिन्नानि भवन्ति, अतः भिन्नानाम् उपासनानां फलमपि भिन्नं भवति न। अतः यथा श्रुतिः वदति तं यथोपासते न, तं परमात्मानं यथोपासते येन रूपेण उपासते तदेव भवति न, सत्ता तद्विषयकमेव फलं प्राप्नोति इति श्रुतेः। छान्दोग्यः अपि वदति यथा क्रतुः नाम संकल्पः ध्यानं, यथा क्रतुः है न, यः उपासकः भवति तस्य यथा संकल्पः भवति नाम ध्यानं भवति, चिन्तनं भवति, कुत्र अस्मिन् लोके यथा तस्य चिन्तनं भवति, लोके पुरुषः भवति तथा इतः प्रेत्य, इतः मरणानन्तरं सः तथैव भवति इति च स्मृतेश्च भगवद्गीतापि वदति यं यं वापि स्मरन् भावं त्यज्यन्ते कलेवरं नाम शरीरं तं तमैवेति कौन्तेय, तं तमेव एति प्राप्नोति हे कौन्तेय सदा तद्भाव भावितः इति। इदानीम् उच्यते यद्यपि एकः आत्मा सर्वभूतेषु केषु स्थावरजङ्गमेषु गूढः तथापि चित्तोपाधि विशेषतारतम्याद् आत्मनः कूटस्थ नित्यस्य एकरूपस्यापि उत्तरोत्तरम् आविष्कृतस्य तारतम्यम् ऐश्वर्य शक्ति विशेषैः श्रूयते कि यद्यपि स्थावर जंगम भूतेषु चराचर भूतेषु सः एक एव आत्मा गूढः वर्तते, किन्तु तथापि किं भवति, सः स्थावर जंगम भूतेषु चराचर भूतेषु एक एव परमात्मा गूढः वर्तते, किन्तु चराचर भूतानां यत् चित्तं वर्तते तत् चित्तम् उपाधि भवति। अतः चित्तोपाधि विशेषतारतम्यात् सर्वेषां चित्तं भिन्नं भिन्नं भवति न, अतः तद् तारतम्यात् तद् एकमेव ब्रह्म चैतन्यं सर्वेषु शरीरेषु समानरूपेण अभिव्यक्तं न भवति, नाम तस्य चैतन्यस्य समानरूपेण अभिव्यक्तिः न भवति, भिन्नभिन्नरूपेण अभिव्यक्तिः भवति। यथा मनुष्यशरीरे अपि चैतन्यम् अस्ति, किन्तु मनुष्यशरीरे तस्य चैतन्यस्य अभिव्यक्तिः काचित् विशिष्टा वर्तते, पशुशरीरे तथा अधिका नास्ति, तत्रापि चैतन्यं तु अस्ति, तत्र अधिका नास्ति। वृक्षशरीरे इतोपि चैतन्यस्य अभिव्यक्तिः न्यूना वर्तते, है न, वृक्षः केवलं श्वसनक्रियां कर्तुं शक्नोति, है न, गमनं कर्तुं न शक्नोति, पशवः गमनं कर्तुं शक्नुवन्ति, पर्वतादिषु अपि चैतन्यम् अस्ति, किन्तु तत्र चैतन्यम् अत्यन्तम् अनभिव्यक्तरूपेण अस्ति, चैतन्यम् अत्यन्तम् अनभिव्यक्तरूपेण, यद्यपि तद् एकमेव चैतन्यम् अस्ति, किन्तु चित्तोपाधि विशेषतारतम्यं वर्तते। अतः विशेषतारतम्यात् तस्य
आत्मनः यद्यपि तद् चैतन्यं कूटस्थं नित्यम् एकरूपम् अस्ति, तथापि तस्य उत्तरोत्तरम् आविष्कृतं एतद् चैतन्यस्य नाम अभिव्यक्तिः भवति। अतः ऐश्वर्यमपि तत्र भिन्नं भिन्नं भवति। यथा देवेषु तत् चैतन्यम् इतोपि स्फुटतरम् अभिव्यक्तं भवति। अतः मनुष्यः केवलं कालज्ञः भवति, देवाः त्रिकालज्ञाः भवन्ति। चैतन्यं तु तत्रापि तदेव चैतन्यम् अस्ति। चित्तोपाधि इत्यस्य कः अर्थः? चित्तोपाधिनां चित्तमेव उपाधि। चित्तं है न, चित्तं नाम अन्तःकरणं, चित्तं नाम अन्तःकरणम्। अतः तत् सर्वेषां भवति, सर्वेषां प्राणिनां भवति अन्तःकरणं, तदेव उपाधि वर्तते। अतः तद् उपाधि विशेषः सर्वेषां विशेषः वर्तते, समानः नास्ति। अतः उपाधि विशेष तारतम्यं वर्तते। तारतम्यम् इत्युक्ते भिन्नं भिन्नं, सर्वेषां मनुष्येषु अपि समानरूपेण नास्ति चित्तं, भिन्नं भिन्नं भवति। अतः चित्तोपाधि विशेष तारतम्यात् किं भवति कि आत्मनः, कीदृशस्य आत्मनः, कूटस्थ नित्यस्य आत्मा कूटस्थ नित्यः वर्तते। न कूटस्थ नित्य इत्युक्ते सर्वदा अविकारी वर्तते। अनन्तरम् एकरूपस्य आत्मा एकरूपः वर्तते। तथापि कूटस्थ नित्यस्य एकरूपस्य आत्मनः विभिन्नानि रूपाणि दृश्यन्ते। कथं दृश्यन्ते? चित्तोपाधि विशेषतारतम्यात् दृश्यन्ते। अनन्तरं विभिन्नानि रूपाणि दृश्यन्ते, तर्हि तदेव कूटस्थ नित्यः एकरूपः आत्मा येषु येषु शरीरेषु अभिव्यक्तं भवति, तस्मिन् शरीरे तस्य आत्मनः ऐश्वर्यं सामर्थ्यमपि एकरूपं न भवति, भिन्नं भिन्नं भवति। ज्ञायते? तद् भिन्नं भिन्नं भवति, तदेव अत्र उच्यते न। अतः तस्य य आत्मानम् आविस्तराम वेद न, अतः तस्य आत्मनः आत्मानं न स्वरूपम् आविस्तरां प्रकटतरं यः वेद, यः उपास्ते, सः तदेव भवति इति ऐतरेयारण्यकं वदति। स्मृतावपि भगवद्गीतायामपि यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंश संभवं न, विश्वरूपदर्शन योगे भगवान् अपि वदति न, तत्र स्वविभूतीनां वर्णनं कृत्वा अन्ते भगवान् वदति कि यद्यद् विभूतिमत्सत्त्वं वर्तते श्रीमदूर्जितमेव वा तत्तदेव अवगच्छ त्वं मम तेजोंश संभवं, मदीयमेव तत्र तेजः वर्तते इति। हाँ, एतत् करोमि इति। यत्र यत्र विभूत्यातिशयः, यत्र यत्र विभूत्यातिशयः, विभूतेः अतिशयः वर्तते, सः सः ईश्वरः इति उपास्यतया चोद्यते। एवं इहापि नाम सूत्रेषु अपि, ब्रह्मसूत्रेषु अपि आदित्यमण्डले हिरण्मयः पुरुषः सर्वपाप्मोदय लिंगात् परः एव इत्युक्ते परमात्मा एव इति वक्ष्यति, स्वयं सूत्रकारः वक्ष्यति अत्र। अनन्तरम् एवम् आकाशस्थलिंगात् इत्यादिषु द्रष्टव्यम्। आकाशाधिकरणे इदं सूत्रम् आगच्छति, तत्रापि एवमेव सः आकाशः उपास्यः वर्तते एवम्। उपास्य इत्युक्ते उपासनायाः विषयः। एवं सद्यो मुक्ति है ना, जीवन मुक्ति नाम विदेह मुक्ति, सद्यो मुक्ति, क्रम मुक्ति है ना। अतः सद्यो मुक्ति कारणमपि आत्मज्ञानं पश्यतु। सद्यो मुक्तेः कारणमपि आत्मज्ञानं वर्तते, क्रम मुक्तेः कारणमपि आत्मज्ञानम् अस्ति। अतः सद्यो मुक्ति कारणमपि आत्मज्ञानम् उपाधि विशेषद्वारेण उपदिश्यमानमपि अविवक्षितोपाधि संबंध विशेषं परापर विषयत्वेन संदिह्यमानं वाक्य गति पर्यालोचनया निर्णेतव्यं भवति न। किं नाम तात्पर्यं किम् अस्ति कि यद्यपि सद्योमुक्ति कारणम् आत्मज्ञानं वर्तते, किन्तु तदेव आत्मज्ञानम् उपाधि विशेषद्वारेण उपदिश्यमानम् अस्ति। उपाधि विशेषद्वारेण इत्युक्ते उपासना द्वारा तद् ज्ञानं श्रुत्या उपदिश्यते। उपासना द्वारा इत्युक्ते ब्रह्म उपास्यं, यथा मनो ब्रह्म इत्युपासीत, आदित्यो ब्रह्म इत्युपासीत, एवं रूपेण बहूनि वाक्यानि आगच्छन्ति। आदित्यः ब्रह्म अस्ति इति, अतः आदित्यस्य ब्रह्मरूपेण उपासनां कुर्यात्। मनो ब्रह्म इत्युपासीत, मनः ब्रह्म अस्ति इति, अतः मनसः ब्रह्मरूपेण उपासनां कुर्यात्
एवं रूपेण उपासना उक्ता भवति। अतः उपदिश्यमानमपि अविवक्षितोपाधि संबंध विशेषम, किंतु यद उपास्यम यद सगुणं ब्रह्म वर्तते तद यद्यपि उपाधि सहितम अस्ति, किंतु अंततो गत्वा तात्पर्येण यद ब्रह्म विवक्षितं वर्तते तत्तु उपाधि संबंध रहितं ब्रह्म एव विवक्षितम् अस्ति सर्वत्र, है ना। अतः अविवक्षित उपाधि संबंध विशेषम, है ना। अतः परापर विषयत्वेन कतिपय वाक्यानि पराविद्यायाः प्रतिपादकानि सन्ति, कतिपय अपराविद्यायाः प्रतिपादकानि सन्ति, कतिपय वाक्यानि परब्रह्मणः प्रतिपादकानि सन्ति, कतिपय अपरब्रह्मणः प्रतिपादकानि सन्ति। तर्हि एवं रूपेण तत्र सन्देहः भवति। यदा एवं रूपेण सन्देहः भवति तदानीं सन्देहस्य निर्णयाय अस्माभिः तत्र वाक्यार्थः कर्तव्यः भवति, विचारः कर्तव्यः भवति। अतः परापर विषयत्वेन सन्देह्यमानं वाक्य गति पर्यालोचनया निर्णेतव्यं भवति, तद् वाक्यं निर्णेतव्यं भवति। कथं तदेव अत्र उच्यते कि यथा इहेव तावत्, इदानीम् अत्रैव सूत्रभाष्ये एव आनन्दमयो अभ्यासात् इति सूत्रमस्ति। यतः आनन्दमयो अभ्यासात्, है ना, इति सूत्रेण अस्माभिः विचारः क्रियते कि एषः आनन्दमयः यः उपास्यत्वेन उक्तः वर्तते सः आनन्दमयः कः? किम् आनन्दमयः जीवः वर्तते, अथवा आनन्दमयः परमात्मा वर्तते, अथवा आनन्दमयः कश्चित् अन्यः पदार्थः वर्तते? सः कः? आदौ अस्माभिः वाक्यगति पर्यालोचनया एवं आनन्दमयः निर्णेतव्यः भवति। एवं एकमपि ब्रह्म अपेक्षित उपाधि संबंधं निरस्तोपाधि संबंधं च। अपेक्षित उपाधि संबंधं नाम सगुणं ब्रह्म, निरस्तोपाधि संबंधं नाम निर्गुणं ब्रह्म च। उपास्यत्वेन ज्ञेयत्वेन सगुणं ब्रह्म यदस्ति तद् उपनिषद्भिः उपास्यत्वेन निर्दिश्यते, निर्गुणं ब्रह्म ज्ञेयत्वेन निर्दिश्यते। अतः उपास्यत्वेन ज्ञेयत्वेन च वेदान्तेषु उपदिश्यते इति प्रदर्शयितुं परो ग्रन्थः आरभ्यते, है ना। अतः आरम्भे अस्माभिः उक्तं किल, इदानीम् इतः परः ग्रन्थस्य किमुत्थानं, किमर्थम् आरम्भः? यतः इदानीमपि संशयः वर्तते, है ना। सगुणब्रह्म विषयक उपासनाम् अपि प्राप्यते, निर्गुणब्रह्म ज्ञेयत्वरूपेण अपि उपनिषद्भिः प्रतिपादितमस्ति। अतः यच्च गतिसामान्यात् इति चेतनकारण निराकरणम् उक्तं, पश्यतु कि यद्यपि यच्च गतिसामान्यात् इति सूत्रेण इति अचेतनकारण निराकरणम् उक्तं, है ना, कि जगतः कारणम् अचेतनं न भवितुमर्हति इति यद्यपि निराकरणम् उक्तम् अस्ति, तदपि पुनः, है ना, पूर्वपक्षिणः यानि चेतनकारणबोधकानि यानि वेदान्तवाक्यानि सन्ति तानि पुनः ब्रह्म व्यतिरिक्तम् अन्यस्मिन् पक्षे, ब्रह्म व्यतिरिक्ते अन्यस्मिन् पक्षे कथञ्चित् योजयन्ति ते पुनः, कथञ्चित् योजयन्ति। अतः तेषामपि निराकरणं पुनः अग्रे कर्तव्यं भवति। अतः तदपि वाक्यान्तराणि ब्रह्म विषयाणि इति व्याचक्षाणेन ब्रह्म विपरीत कारण निषेधेन, ब्रह्म विपरीतं किमपि जगतः कारणं न भवितुम् अर्हति, अतः ब्रह्म विपरीत कारण निषेधेन प्रपञ्च्यते, तस्य वर्णनं क्रियते। अतः इदानीम् इतः परस्य ग्रन्थस्य अभ्युत्थानम् अस्ति। इदानीम् इतः परम् एकैकं वाक्यं, विषयवाक्यं स्वीकृत्य विचारः प्रवर्तते। तद्वयं श्वः पश्यामः। स्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं, शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः।